ॐ नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय स्थूलरोम्णे च वै पुनः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमोऽस्तु कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो नीलमधुकाय नीलोत्पलनिभाय च नमो घोराय रौद्राय भीषणाय कराळिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्कराभयदाय च अधो दृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसादग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधाताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं हृष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। ॐ नमस्ते कोणसंस्थाय पिङ्गळाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रैद्रदेहाय नमस्ते चान्तकाय च नमस्ते यमसंज्ञाय नमस्ते सौरये विभो। नमस्ते मन्दरूपाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु मे देव वरार्धोऽहमुपागतः। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। ॐ नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय स्थूलरोम्णे च वै पुनः। नमो दीर्घाय शुष्काय कालदंष्ट्र नमोऽस्तु ते। नमोऽस्तु कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो नीलमधुकाय नीलोत्पलनिभाय च नमो घोराय रौद्राय भीषणाय कराळिने। नमस्ते सर्वभक्षाय बलीमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु। भास्कराभयदाय च। अधोदृष्टे नमस्तेऽस्तु संवर्तक नमो।